एकदन्तं द्वितीयकं तृतीयकृष्णापिङ्गाक्षं ग्रं चतुर्थं लम्बोदारं पञ्चं च षष्ठं विकटमेव च सप्तं विघ्नराजं च तुम्रवर्णं तथाष्टमं नवम् दशं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नभयं तस्य र्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं चपेत् गणपतिस्तोत्रं षड्भिमांसे फलं लभयेत् सव लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसा श्री नारद पुराणी स्तोत्र गणपती गणपति दादानी जय